ॐ श्री आञ्जनेयाष्टोत्तरशतनामावली ॐ आञ्जनेयाय नमः ॐ महावीराय नमः ॐ हनुमते नमः ॐ मारुतात्मजाय नमः ॐ तत्त्वज्ञानप्रदाय नमः ॐ सीतादेवीमुद्राप्रदायकाय नमः ॐ सर्वग्रहविनाशिने नमः ॐ भीमसेनसहायकृते नमः ॐ परविद्यापरिहाराय नमः ॐ परसौर्यविनाशकाय नमः ॐ परयन्त्रनिराकर्त्रे नमः ॐ परमन्त्रप्रभेदकाय नमः ॐ सर्वदुःखहराय नमः ॐ सर्वलोकचारिणे नमः ॐ मनोजवाय नमः ॐ पारिजातद्रुमूलस्ताय नमः ॐ सर्वबन्धविमोक्त्रे नमः रक्षो रक्षोविध्वंसकारकाय नमः ॐ सर्वयन्त्रात्मकाय नमः ॐ कपीश्वराय नमः ओं महाकायाय नमः ॐ सर्वरोगहराय नमः ॐ सर्वविद्याप्रदाय नमः ॐ सम्पत्प्रदायकाय नमः ं कपिसेनानायकाय नमः वों भविष्यचतुराननाय नमः वों कुमारब्रह्मचारिणे नमः वों रत्नकुण्डलदीप्तिमते नमः वों सञ्चलद्वालसन्नद्धलम्बमान शिखोज्वलाय नमः वों महाबलपराक्रमाय नमः ं कारागृहविमोक्त्रे नमः ॐ श्रृङ्खलाबन्धमोचकाय नमः ॐ सागरोत्तारकाय नमः ॐ प्राज्ञाय नमः ॐ रामदूताय नमः ॐ प्रतापवते नमः ॐ वानराय नमः ॐ लङ्किनीभञ्जनाय नमः ं श्रीमते नमः ॐ सर्वमन्त्रस्वरूपिणे नमः ॐ सर्वतन्त्रस्वरूपिणे नमः वं गन्धमादनशैलस्ताय नमः वं लङ्कापुरविदाहकाय नमः वों सुग्रीवसचिवाय नमः ओं धीराय नमः वं सूराय नमः ं दैत्यकुलान्तकाय नमः वों सुराचिताय नमः वों महातेजसे नमः वों प्रभवे नमः वों बलसिद्धिकराय नमः वों केसरिसुताय नमः वों सीताशोकनिवारकाय नमः वं अञ्जनागर्भसम्भूताय नमः ॐ बालार्कसदृशाननाय नमः वं विभीषणप्रियकराय नमः ॐ दशग्रीवकुलान्तकाय नमः ओं लक्ष्मणप्राणदात्रे नमः वो वज्रकायाय नमः वों महाद्युतये नमः ओं चिरञ्जीविने नमः ॐ रामभक्ताय नमः ओं दैत्यकार्यविघातकाय नमः ॐ अक्षहन्त्रे नमः ओं काञ्चनाभाय नमः ओं पञ्चवक्त्राय नमः ओं महातपसे नमः ओं विजितेन्द्रियाय नमः वों सिंहिकाप्राणभञ्जनाय नमः ावनमर्दनाय नमः ओं स्फटिकाबाय नमः ओं वागधीशाय नमः ओं नवव्याकृतिपण्डिताय नमः वो चतुर्बाहवे नमः ओं दीनबन्धवे नमः ओं महात्मने नमः ओं भक्तवत्सलाय नमः ॐ रामचूडामणिप्रदाय नमः ॐ कामरूपिणे नमः वों पिङ्गलाक्षाय नमः वों वाग्दिमैनाकपूजिताय नमः वों कबलीकृतमात्ताण्डमण्डलाय नमः वों दान्ताय नमः वों शान्ताय नमः वों प्रसन्नात्मने नमः वों शतकण्ठमदापहृते नमः वों योगिने नमः ॐ रामकदालोलाय नमः ॐ सीतान्वेषणपण्डिताय नमः वों वज्रधंष्ट्राय नमः वं वज्रनकाय नमः वो रुद्रवीर्यसमुद्भवाय नमः वों सञ्जीवननगाहत्रे नमः वों सुचये नमः भों वाग्मिने नमः भों दृढव्रताय नमः ॐ कालनेमिप्रमदनाय नमः वं हरिमर्कटमर्कटाय नमः ओं इन्द्रजित्प्रहितामोघब्रह्मास्त्रनिवारकाय नमः ॐ पाद्धध्वजाग्रसंवासिने नमः ओं शरपञ्जरभेदकाय नमः ओं दशबाहवे नमः ॐ लोकपूज्याय नमः ॐ जाम्बवत्प्रीतिवर्धनाय नमः ॐ सीता समेत श्रीरामपादसेवा धुरन्धराय नमः